हरि ओम गंगे च मणि च गदावरि सरस्वती नर्मदे नंदी कुरुद्रगा गंगा प्रवास एतानि पुण्यतीर्थानि आरात्रिक काले भवन्तं विष्णोर्विष्णोर्विष्णोद्य पुण्यानि मार्गशीर्षे त्रयोदश्यां शुक्ले च शुक्रवासरे भरण्यं मे स्वरासो श्री चन्द्रमस्यार्कवा वृश्चिके महाराष्ट्रेऽस्मिन् अकोला बोरगामेति नगरे सचिन भक्तगृहे चूर्णविंशवर्षसंस्मृतिः प्रथमगृहबहिर्गत्या अहमाशं च पथिकः गौतमगोत्रवंशस्य कैलासलोचनात्मकः करिष्ये चाभिषेकं च कनकेशबुधेशयोः सप्तमुखीयनृसिंह लक्ष्म्या श्रीतेन सत्कृतं जय श्रीकर कैलास गोपीनाथो पितृपिता चन्द्रमण्योदरयश्च श्रीराम भीमसहितं वासुदेवेन रेखया चांसजार्मे प्रियतमा वैद्यनाथश्च नृसिंहो कालो केदाररूपिणः श्रीकृष्णेशान विघ्नेश्वरो कान्ताजयश्च मे श्रीपतिभ्रातृगौरी शङ्कर महेन्द्रसहितं श्रीचन्दनकान्तनिवास वल्लभादिसुताजय सत्यव्रतेन राजश्च सर्वे सन्तु सुखिनः सत्यजिदात्मनात्मस्तु श्रीविष्णुमन्दिराश्रितः ज्येष्ठभ्रातृसुतात्मा तृप्तिशिरस्तु हि कामना श्रीकृष्णाङ्कितराकेषु हेमन्त हिमताजय कामाळपुत्रसतीषु धीराज रामसन्तकः ॐ जय श्रीप्रकाशश्च वीरसिंहस्वरूपिण गजाननानिलप्रीत्या प्रेमकुसुममानुषः सुरेश अथर्वकिशोर प्रवीण निर्मलामतिः प्रमीळा ललिता माता मनललितमाता वार्धकेऽपि सुचञ्चला मणिशेषविजयश्री सार्थकसम्पदार्जकः सचिनांशूलदेवश्री कान्तानीतात्मको प्रियः गौतमगोत्रजा सर्वे भरद्वाजीयगोत्रजः कश्यपकौच्छसा सर्वे वत्सगोत्रजाः प्रियाः पितृमातृकुलयुर्मे भ्रातृभग्निगणाश्च मे प्रियतमाश्च सदैव सन्तु सौभाग्यशालिनः। हरि ओम्। अथ ईशावास्योपनिषत्। ईशावास्यमिदं सर्वं यत्किञ्चिज्जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृध्र कस्यचि धनं कुर्वन्नेवेह कर्माणि जीविशेषतं समाः एवं त्वायिनान्यथेतुस्ते न कर्म लिप्यते नरे आशुर्यानां ते लोका अन्धेन तमसा वृता तंस्ते प्रेत्यभिगच्छन्ति ये केचात्मनो जनाः अनेजादेकं मनुषो जवियोनैनाद्देवा आप्नुवन् पूर्वमर्षत् तद्धावतु अन्यानतेतिष्ठ तस्मिन्नपमातरीश्वा दधाति तदेजति तनिजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्याशवायतः यस्तु सर्वाणि भूतानि आत्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतानि आत्मैवाभूद्विजानत
तत्र कोमहकः शोक एकत्वमनुपश्यत सापर्जगा शुक्रमकायमाभ्राणमस्नाभिरं सुधम पापविद्धं कबीर्मानीषि परिभूः स्वयंभूर्याथा तत्युतो अर्थं व्यदधात् सरस्वतीभ्यः समाभ्यः अन्धं तमः प्रविशन्ति ये अविद्यामुपासते तत भूय एव ते तमूयाहुर्विद्ययां रताः अन्यदेवाहुर्विद्यया अन्यदाहुरविद्यया इति शुश्रुमधीराणं येनास्तद्विचचकिरे विद्यां च यस्तद्वेदो वयं स अविद्ययामृतं तीर्त्वा विद्ययामृतमश्नुते अन्धं तमः प्रविशन्ति ये असम्भूतिमुपासते तत भूय इव ते तमूयाहुः सम्भूत्यां रहताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीराणं येनास्तद्विचचकिरे सम्भूतिं च विनाशं च यस्तद्वेदो वयं स विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्य पीहितं मुखं सत्यं पूषन्नपावृणो सत्यधर्माय दृष्टये पूषन्नेकाश्रयामाशूर्य प्राजापत्यविभुरस्मिन् समूहते यो यत्ते रूपं कल्याणतमं तत्ते पश्यामि योषावशो पुरुषाशोऽहमस्मि वायुरानीलममृतमथिजं भस्मन्तं शरीरम् ॐ क्रतो स्मरकृतं स्मरकृतो स्मरकृतं स्मर अग्नेनय सुपथाराय अस्मान् विश्वानि देव वयुनानि विद्मः यो योध्यस्मजुहुराणमेन भूयिष्ठं ते नमः उक्तिं विधेम ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि हरि ओं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्भिजानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ओम नीलाचल निवास नित्याय परमात्मने बलभद्र सुभद्राभ्यं जगन्नाथाय नमो नमः। ओम नमस्तेस्तु महामाय श्रीपीठ स्वरूप जते संगधरहस्ते महालक्ष्मी नमस्ते नमस्ते गरुड़ारूढ़े कुलासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्ते नमस्ते गरुड़ारूढ़े कुलासुर भयंकरी सर्व पाप हरे देवी महालक्ष्मी नमस्ते ओम जा देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः जा देवी सर्वभूतेषु विश्वकल्याणकारकरूपेण संस्थिता नमस्तस्यै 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 नमो नमः हरि ओम श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव त्वमेव माता पिता त्वमेव बन्धुसखा त्वमेव विद्याद्रविणं त्वमेव सर्वं मम देवदेव सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् श्रीलक्ष्मीनृसिंहाभ्यां नमो नमः ओम श्रीलक्ष्मीनृसिंहाय नमो नमः सप्तमुखी नृसिंहाय सह सप्तमुख्य महालक्ष्मी नमस्ते ओम लक्ष्मीनृसिंहाभ्यां नमो नमः ओम विश्वगर्भाय नमो नमः ओम विश्वगर्भाय नमो नमः ओम विश्वगर्भाय नमो नमः ओम विश्वगर्भाय नमो नमः सर्वेषां बुद्धं प्रतिभवतु सर्वेषां मङ्गलं भवतु कोऽपि क्षुधातुशासनं भवतु सर्वेषां मङ्गलं भवतु सर्वेषां कल्याणं भवतु येषां नामानि मया न उच्चारितानि तेषां सर्वेषां मङ्गलं भवतु आकीट ब्रह्मजात सर्वेषां मङ्गलं भवतु सर्वेषां मङ्गलं भवतु कोऽपि दरिद्रः न भवतु सर्वेषां गृहे
धनधान्येन परिपूर्णं भवतु। ओम कनकधारा स्तोत्र माध्यमेन दत्तं मया कृतं तत्सर्वं श्रीलक्ष्मीनृसिंहार्पणमस्तु। सर्वेषां कल्याणाय विश्वकल्याणाय समर्पितमस्तु। श्रीलक्ष्मीनृसिंहाभ्यां नमो नमः। ओम श्री गुरुचरणाभ्यां नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्री गुरवे नमो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। सर्वेभ्यो ऋषिभ्यो नमो नमः। सर्वेभ्यो ऋषिभ्यो नमो नमः। सर्वेभ्यो पितृपुरुषेभ्यो नमो नमः। सर्वे पितृपुरुषाः समागत्य स्वस्व पुण्यबलेन वैकुण्ठं प्रति गच्छन्तां सर्वे पितृलोकाः पितरः सुखेन वैकुण्ठे निवसन्तु। सर्वेषां मङ्गलं भवतु। ये मम जातारः सन्ति जातॄणां ये पितरः सन्ति ते अपि वैकुण्ठधामे निवसन्तु। सर्वेषां मङ्गलं भवतु। सर्वेषां मङ्गलं भवतु। सर्वेषां मङ्गलं। श्रीहरिनारायण नमो नमः। श्रीलक्ष्मीनृसिंहार्पणमस्तु। नमो नमः।